ॐ श्री गुरुभ्यो नमः हरिः ॐ एवि चत्वारः स्तोमाः कृतन्तत अथ ये पञ्च कलिः सः तस्मात् चतुष्टोमः तच्चतुष्टोमस्य चतुष्टो भक्तम् तदाहुः कथममनितानि ज्योति दश सप्तदश एव विपुंसः एताम् विवावदानि ज्योतिपुंश्री य एतस्य स्तोमाः सोऽब्रवीत् सप्तदशेन ह्रियमाणाभिलेषि भिषज्यतमेति तमश्विनोधानाभिरभिषज्यताम् पूषाकरम्भेण भारतीपरिवापेण मित्रावरोपयस्य तदाहुः यदश्विभ्याम् धाराः पूष्णकरम्भः भारत्यै परिवापः मित्रावरुणयोपयस्याथ कस्मादेतेषाम् हविषामिन्द्रमेव यदन्तीति एताह्येरम् देवता इति ब्रूयात् एतैरहविर्भिरभिषज्यस्तस्मादिति ष्टाकपालेन प्रातः सवने भिषजन् रुद्रा एकादशकपालेन मार्धम् दिने सवने एते देवा द्वादशकपालेन तृतीयसवने स यदष्टाकपालान् प्रातः सवने कुर्यात् एकादशकपालान् मार्धम् दिने सवने द्वादशकपालागस्तृतीयसवने विलोपतद्यग्नस्य प्रियेता एकादशकपालानेव प्रातः सवने कुर्यात् एकादशकपालान् मार्धम् दिने सवने एकादशकपालागस्तृतीयसवने यज्ञस्य स नो भक्त्वाय तदाहो यतसूनाम् प्रातः सवनम् रुद्राणाम् मार्धम् दिनकुम् सवनम् विश्वेषाम् देवानाम् तृतीयसवनम् अथ कस्मादेतेषाकुम् हविषामिन्द्रमेव यदन्तीति एताह्येनम् देवता इति ब्रूयात् एतैरहविद्भिरभिषज्यस्तस्मादिति तस्यावाचोपपादादपिभयोः तमेतेषु सप्त सुछन्दस्वश्रयन् यदश्रयन् तच्छ्रायन्ते यस्य श्रायन्ते च त्वम् यदवारयन् तद्वारवन्ति यस्य वारवन्ति यत्त्वम् तस्यावात एवावपादादविभयोः तस्मा एतानि सप्तचतुरुत्तराणि छन्दादिष्टुपादतुः तेषामपि त्रीण्यरिच्यन्ता अत्रीण्यगभवन् स बृहतीमेवास्पृशत दाभ्यामक्षराभ्याम् अहोरात्राभ्यामेव तदाहुः यद्दोषमासा देवाक्षरा बृहति मासा देवाक्षरा बृहति यस्यान्त प्रत्यतिष्ठत् द्वादश पूर्णमास्यः द्वादशार्थकाः द्वादशामावास्याः एषामावसा देवाक्षरा बृहति यस्यान्तत्प्रत्यतिष्ठदिति यानि च छन्दागस्यत्यरिच्यन्ता यानि च नोदभवन् तानि निर्वीर्याणि हीणान्यमन्यन्ता सा ब्रवीर्बृहति मामेव भूत्वा मामुपसद्दश्रयतेति चतुर्भिरक्षरैर्मष्टुब्रहतीन्नोदभवत् चतुर्भिरक्षरैः पङ्क्तिर्बृहतीमत्यरिच्यता तस्यामेतानि चत्वार्यक्षराण्यपच्छिद्या दधात् ते बृहते एव भूत्वा बृहतेमुपसमश्रयताम् अष्टाभिरक्षरैरुष्णिग्बृहतीन्नोदभवत् द्वादशभिरक्षरैर्जपति बृहती भक्तिरिच्यता तस्यामेधा
छन्दोरथमास्थाय एतमध्वानमनुसञ्चरति यौचैनमेवं वेद अग्नेः कृत्तिका यौचैनमेवं वेद हरिः ओ